अभिवादये अहमस्मि गवीश द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः नॉर्वे यात्रायाः द्वितीयं दिनमद्य ओस्लो इत्यत्र आयोज्यमाने तृतीये भारत नॉर्डिक शिखर सम्मेलने असौ सहभागितां कुर्यात्। प्रधानमंत्री नरेंद्र मोदी नॉर्वे इत्यत्र व्यापारानुसंधान शिखर सम्मेलने कृतवान् संबोधनं। व्यापारिणः समवायाः च निवेशार्थम् अनेन आमन्त्रिताः। नॉर्वे देशे सर्वोच्चं ग्रैंड क्रॉस ऑफ द रॉयल नॉर्वेजियन ऑर्डर ऑफ मेरिट इत्याख्येन सम्मानेन प्रधानमंत्री मोदी अभवत् सम्मानितः। पंचदेशानां यात्रायाः अन्तिमे चरणे प्रधानमंत्री मोदी अद्य इटली देशं प्राप्नुयात्। विभिन्नक्षेत्रेषु भारतस्य रणनीतिकसहभागितायाः दृढीकरणमस्ति तदीययात्रायाः उद्देश्यम्। केन्द्रीय गृह सहकारिता मंत्रिणः अमित शाहस्य छत्तीसगढ़ प्रवासक्रमः। मध्य क्षेत्रीय परिषदः 26तमस्य उपवेशनस्य कुर्यात् असौ अध्यक्षताम्। चतुर्णां राज्यानां मुख्यमन्त्रिणः तत्र भवेयुः सम्मिलिताः। संयुक्तराज्यामेरिका देशस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य वक्तव्यम्। खातिदेशानाम् अभ्यर्थनायाः अनन्तरम् एतावता अपसृतम् ईरान देशे आक्रमणसङ्कटम्। ईरान देशे पुनरेकवारं संघर्षविरामस्य समयस्वीकरणार्थं सबलं संसूचनम्। उत्तरवर्तिनि मध्ये भारते च भीषणा घर्मस्थितिः। उष्णवातस्य स्थितिः सप्ताहं यावत् भवेत् इत्यस्ति संभावना। आयुष मंत्रालयेन जनसामान्याय संचेतना प्रकाशिता। सम्प्रति च वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेंद्र मोदी नॉर्वे देशस्य यात्रायामस्ति। एतस्मिन् क्रमे असौ अकेरशस् कासल इत्यत्र प्राप्तवान्। तत्र च नॉर्वे देशस्य प्रधानमन्त्रिणः मोदिनः स्वागतं विहितवान्। प्रधानमन्त्रिणः मोदिनः नॉर्वे यात्राक्रमे तदीये सम्मानने विशेष भोजस्य आयोजनं कृतं गतम्। प्रधानमन्त्रिणः अभिनन्दनं कर्तुं तत्र सांस्कृतिककार्यक्रमाः अपि प्रस्तुताः अभवन्। विश्वमंचे भारतस्य प्रतिष्ठा समेधमाना अस्ति। पुनरेकवारं प्रधानमंत्री नरेंद्र मोदी वैश्विकं सम्माननम् आप्नोत्। नॉर्वे देशस्य राजा प्रधानमन्त्रिणे मोदिने देशस्य सर्वोच्चं ग्रैंड क्रॉस ऑफ द रॉयल नॉर्वेजियन ऑर्डर ऑफ मेरिट इत्याख्यं सम्माननं प्रदत्तवान्। एतेन सम्मानेन एतावता प्रधानमन्त्रिणा मोदिना विश्वस्य विभिन्नदेशेभ्यः आप्तानाम् अन्ताराष्ट्रियसम्माननानां संख्या 32 समभवत्। भारतस्य वैश्विकी प्रतिष्ठा अनेन प्रकीर्तिता सञ्जाता। इतः पूर्वं स्वीडन देशे अपि प्रधानमन्त्रिणे सर्वोच्चसम्माननं तत्रत्या राजकुमार्यया प्रदत्तं गतम् इति अवधानयोग्यः विषयः। प्रधानमंत्री नरेंद्र मोदी सम्प्रति नॉर्वे देशे एव अस्ति। असौ अद्य ओस्लो इत्यत्र आयोज्यमाने तृतीये भारत नॉर्डिक शिखर सम्मेलने सहभागितां कुर्यात्। इतः पूर्वं प्रधानमंत्री नरेंद्र मोदी भारत नॉर्वे व्यापारानुसंधान शिखर सम्मेलने संबोधनं कृतवान्। सम्मेलने नॉर्वे देशस्य प्रधानमंत्री योनस गार स्टोरा इत्यसौ अपि सम्मिलितः आसीत्। प्रधानमंत्री मोदी तत्र 12 वर्षेषु भारते बृहत् स्तरे जातानां परिष्काराणाम् उल्लेखमपि कृतवान्। भारतस्य भव्याम् आर्थिकविकासयात्राम् इङ्गीकृत्य प्रधानमंत्री नॉर्वे देशस्य समवायान् भारते निवेशं कर्तुं निमन्त्रणं प्रदत्तवान्। प्रधानमन्त्रिणा तत्रैव भारते पोषण स्वास्थ्य स्वच्छोर्जादि क्षेत्रेषु अवसराणाम् उल्लेखः अपि कृतः। 2030 तक हमने 500 गीगावाट क्लीन एनर्जी और 5 मिलियन टन ग्रीन हाइड्रोजन प्रोड्यूस करने का टारगेट रखा है। क्लीन एनर्जी इन्वेस्टमेंट नॉर्वे वेल्थ फंड की भी
प्राथमिकता है। मैं नॉर्वे को भारत के क्लीन एनर्जी फ्यूचर में अहम हिस्सेदार बनने के लिए आमंत्रित करता हूं। प्रधानमंत्री तत्र उक्तवान् यदा खाद्येन्धन उर्वरक सुरक्षादीनि वैश्विक समाह्वानानि संवृत्तानि एतस्यां स्थित्यां भारत नॉर्वे देशौ मिलित्वा समाधानं कुरुतः। प्रधानमंत्री नॉर्वे देशस्य समवायेभ्यः आमन्त्रणमपि कृतवान् यत् ते भारते निवेशम् अभिवर्धयेयुः इति। भारत एमआरओ, ग्रीन शिपिंग और मैरीटाइम सर्विसेज सभी में एक ग्लोबल हब बन रहा है। आज नॉर्वे के करीब 10% शिप इंडिया में बनते हैं। क्या हम इसको अगले 5 वर्ष में 25% तक ले जा सकते हैं क्या? और मैं मानता हूं मुश्किल काम नहीं है। अब गति पकड़ ली है हमने, थोड़ा बड़े टारगेट के साथ बड़े कदम की जरूरत है। तत्रैव नॉर्वे देशस्य प्रधानमन्त्रिणा नरेन्द्र मोदिनः सहयोगः अपि दृढतरः संसूचितः। The trade agreement we have signed is unique. We have never made that kind of commitment in terms of expanding our investment, creating 1 million jobs in India over time. So that's where we are now, and we are very happy that we get off to such a good start. We are natural partners, actually complementary partners in a certain range of areas, and the cooperation is already extensive. प्रधानमंत्री नरेन्द्र मोदी पञ्चदेशानां यात्रायाः अन्तिमे चरणे अद्य इटली देशं प्राप्नुयात्। एतस्याः यात्रायाः उद्देश्यं विभिन्नक्षेत्रेषु भारतस्य रणनीतिकसहभागितायाः दृढीकरणमस्ति। प्रधानमंत्री नॉर्वे देशस्य अनन्तरम् इटली देशं प्राप्नुयात् इति अवधातव्यम्। केन्द्रीय गृह सहकारिता मंत्री अमित शाहः दिवसेषु एतेषु छत्तीसगढ़ राज्यस्य प्रवासे अस्ति, यत्र अद्य असौ मध्यक्षेत्रीय परिषदः 26 समुपवेशनस्य अध्यक्षतां कुर्यात्। समुपवेशने एतस्मिन् चतुर्णां राज्यानां मुख्यमन्त्रिणः अपि सम्मिलिताः भवेयुः। अमित शाहः तावत् ततः परं वार्ताहरान् अपि सम्बोधयेत्। इतः पूर्वं गृहमन्त्री ह्यः बस्तर जनपदस्य नेतानार ग्रामं गतवान्, यत्र तेन वीरशहीद गुण्डाधुर इत्येतस्य प्रतिमाम् आलक्ष्य माल्यार्पणपूर्वकं श्रद्धाञ्जलिः अपि अभ्यर्थितः। गृहमन्त्री केन्द्रीयारक्षितारक्षिबलस्य सुरक्षाशिबिरं जनसुविधाकेन्द्रत्वेन अपि तत्र समारब्धवान्। केरलम् इत्यत्र वीडी सतीशन् इत्यसौ ह्यः मुख्यमन्त्रिपदसम्बद्धं शपथं स्वीकृत्य स्वदायित्वजातं निभालयितुं सन्नद्धः जातः। राज्यपालः राजेन्द्र विश्वनाथ आर्लेकरः इत्यसौ तस्मै अथ तदीय 20-संख्याकमन्त्रिमण्डलीय सदस्येभ्यः च भव्ये समारोहे शपथं दापितवान्। ज्ञातव्यमस्ति यत् एतस्मिन् मन्त्रिमण्डले कांग्रेस, IUML, RSP, CMP, केरल कांग्रेस इत्येतेषां दलानां नेतारः अपि समाविष्टाः सन्ति। इह 2 महिले, 2 अनुसूचितजातिसम्बद्धौ अथ 14 नूतनाः च सम्मिलिताः सन्ति। ह्यः सम्पन्ने शपथग्रहणसमारोहे तावत् कांग्रेस दलीयाध्यक्षः मल्लिकार्जुन खड़गे इत्यसौ अथ राहुल गान्धिः, प्रियंका गान्धी वाड्रा, केरलम् इत्यस्य पूर्वमुख्यमन्त्री पिनराई विजयन् इत्यसौ अन्ये वामपन्थिनः अथ भाजपा इत्येतस्य दलस्य प्रतिनिधयः अपि उपस्थिताः आसन्। वस्तुतः सद्यः एव केरलम् इत्याख्ये राज्ये अनुष्ठिते विधानसभानिर्वाचने 40 आसनेषु UDF इत्येतेन दलेन 2 आसनानि, LDF इत्येतेन दलेन 35 आसनानि, भाजपा इत्येतेन दलेन च 3 आसनानि जितानि आसन् इति। प्रधानमंत्री नरेन्द्र मोदी सामाजिकान्तर्जालपटले X इत्यत्र केरलम् इत्येतस्य राज्यस्य नवमुख्यमन्त्रिणं स्वसन्देशेन वर्धापितवान्। प्रधानमन्त्रिणा मोदिना तत्र लिखितं केरलं मुख्यमन्त्रिपदव्यै शपथस्वीकरणम् आलक्ष्य वीडी सतीशन् वर्याय हार्दिकं वर्धापनं। तदीयकार्यकालार्थं मदीयाः शुभकामनाः। केन्द्रप्रशासनं केरलं प्रशासनाय जनाकाङ्क्षाप्रपूरणमुद्दिश्य सर्वविधं सम्भवसहयोगं प्रदातुं समाश्वासयति।
दिल्ली मद्यनीत्यादि सम्बद्धे प्रकरणे अद्य अरविन्द केजरीवाल सिसोदियादिकस्य आरोपात् मोचनाय याचिका विरुद्धं वादश्रवणं दिल्ल्युच्चन्यायालये भवेत्। वस्तुतः केन्द्रीयान्वेषणाभिकरणेन पूर्वं दिल्ल्युच्चन्यायालये याचिका विहिता आसीत्। अद्य दिल्ल्युच्चन्यायालयस्य न्यायमूर्तेः मनोज जैनस्य पीठं तद्याचिका विरुद्धं वादश्रवणं कुर्यात्। प्रकरणान्तरे तावत् न्यायमूर्ति नवीन चावला रवीन्द्र डुडेजा इत्येतौ अपि स्वपीठे वादश्रवणं विधातुम् अद्य एव सन्नद्धौ भवेताम्। संस्कृतभारत्याः यूनाइटेड किंगडम्स स्थितेन एकांशेन लंडन समीपस्थस्य संस्कृतानुरागिभ्यः त्रिदिनात्मकं सम्भाषणशिबिरम् अनतिचिरमेव वूस्टर नगरे आयोजितं गतम्। 65 जनाः शिबिरेऽस्मिन् सोत्साहं भागं गृहीतवन्तः। एतस्मिन् शिबिरे नीदरलैंड्स, आयरलैंड इत्येताभ्यां देशाभ्याम् अपि शिबिरार्थिनः समुपस्थिताः आसन्। शिबिरार्थिनः तत्र स्वीयं सम्भाषणकौशलं वर्धयितुम् अभ्यासान् कृतवन्तः। दैनिकव्यवहारे च संस्कृतं प्रयोक्तुं सत्सङ्कल्पं च विहितवन्तः। सम्भाषणेन सह पञ्चतन्त्रादिकमधिकृत्य पाठनमपि तत्र अभवत्। ऑक्सफोर्ड विश्वविद्यालयस्य प्राध्यापकः दिवाकराचार्यः एतस्मिन् शिबिरे मार्गदर्शकत्वेन उपस्थितः आसीत्। अतिथिरूपेण च केनडादेशात् सम्प्राप्तौ संस्कृतभारत्याः कार्यकर्तारौ दिशा हर्षमहोदयौ पाठने अन्यत्र च साहाय्यं कृतवन्तौ इति। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य वक्तव्यं समक्षमायातं। खातिदेशानाम् अभ्यर्थनायाः अनन्तरम् एतावता ईरान देशे आक्रमणं सङ्कटम् अपसृतं भवेत् इति वचनं तेन उक्तम्। ईरान देशे पुनरेकवारं सङ्घर्षविरामस्य समयस्वीकरणार्थं सबलं संसूचनं समक्षमागतम्। उत्तरवर्तिनि मध्ये च भारते भीषणा घर्मस्थितिः आलोक्यमाना अस्ति। उष्णवातस्य स्थितिः सप्ताहं यावत् भवेत् इति विभागेन संभावना प्रकाशिता अस्ति। तावत् ऋतुविभागेन जनसामान्येभ्यः सञ्चेतना एतस्मिन् सन्दर्भे प्रकाशिता अस्ति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।